किटतक किटतक धी धी किटतक किटतरे किटतक नडवासिको तुम तुम किटतक किटतरे किटतक नम नम किटतक किटतरे किटतक ता झटपट निध झटपट मज्झटमा पठमा निध झटपट झटमन् पठमन् निध झटपट द्वेधा यच्छते रोज మామగారు మల్లెడి వీర వెంకట సత్యనారాయణ గారు ప్రవీణ గారు దంపతులు తమ అల్లుడికి ఇవ్వబడినటువంటి వివాహ వస్త్రములు మధుపర్క వస్త్రములు ముహూర్తవాద్యం. మంచువారి పెళ్లి మహోత్సవానికి అందరికీ కూడా స్వాగతం సుస్వాగతం. వచ్చిన వాళ్ళందరికీ కూడా మంచు మనోజ్ వివాహము అత్యంత కన్నుల పండుగగా జరుగుతుంది. అందులో భాగంగా ముందుగా అబ్బాయిని కళ్యాణ మంటపంలోకి తీసుకురావడం జరిగింది. గణపతి పూజ, పుణ్యాహ వాచనము, రక్షాబంధనము, అలాగే నవగ్రహ పూజ, అష్టదిక్పాలక పూజ, అన్ని పూజలు కూడా చక్కగా శాస్త్రోక్తంగా చిరంజీవి మంచు మనోజ్ని ఆశీర్వదించడం కోసమై బ్రాహ్మణోత్తముల చేత చక్కగా జరగబడినది. వచ్చిన వాళ్ళందరూ కూడా చక్కగా నూతన కాబోయే వధూవరులని ఆశీర్వదించడం కోసం ఆశీనులు కండి. ఇప్పుడు అబ్బాయికి వాళ్ళ మామగారు నూతన వస్త్రాలు సమర్పించినారు. ఇప్పుడు వరపూజ చేసి నూతన వస్త్రాలు సమర్పించినారు. ఇప్పుడు పెళ్లి కొడుకు చిరంజీవి మంచు మనోజ్ వెళ్ళి నూతన వస్త్రధారణ చేసుకొని వస్తారు. ఈలోగా ఓం తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపతే తే అంఘ్రియుగం స్మరామి. లక్ష్మీశో భువనత్రదే నివసతో దేవాన్ మనుష్యో రదాన్ సంస్థాతో కరుణానిధిం కరుణయా మార్తాండవంశేజనౌ కౌసల్యానిగర్భసంభవభృతే జన్మన్య సాధారణే జాతే శ్రీ రఘునాయకస్య జననౌ శ్రీజాతిదం మంగళం. లక్ష్మీనారాయణ ధ్యాన సావధాన. గురు బ్రహ్మ గురు విష్ణు గురుదేవ గట్టి మేళం. ముహూర్తవాద్యం గట్టి మేళం. సర్వలోకానాం విభజే భవరోగిణాం విభజే సర్వవిద్యామూర్తి. ముహూర్తవాద్యం. भवन्तो महान्तो न गृह्णन्तु अजं मुहूर्तस्य मुहूर्तोऽस्तु प्रतिष्ठितमस्तु। ओम केशवाय नमः, नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः, ओम विष्णवे नमः, ओम मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः, ओम वामनाय नमः, ओम श्रीधराय नमः, ओम ऋषिकेशाय नमः, ओम पद्मनाभाय नमः, ओम दामोदराय नमः, ओम संकर्षणाय नमः, ओम वासुदेवाय नमः, ओम प्रद्युम्नाय नमः, ओम अनिरुद्धाय नमः, ओम पुरुषोत्तमाय नमः, ओम अधोक्षराय नमः, ओम नारसिंहाय नमः, ओम अच्युताय नमः, ओम जनार्दनाय नमः, ओम उपेन्द्राय नमः, ओम हरये नमः, ओम श्रीकृष्णाय नमः, ओम श्रीकृष्ण परब्रह्मणे नमो नमः। तिष्ठन्तु भूतपिशाचाः एते भूमिपारकाः एतेषामविरोधेन ब्रह्मकर्म समारभेत्। गायत्री छन्दः प्राणायामे विनियोगः अङ्गुल्यक्रैः नासिकाग्रं संपीड्यं पापनाशनं प्राणायाम इदं प्रोक्तं ऋषिभिः परिकल्पितम्। ओम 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 श्री परमेश्वर प्रीत्यर्थं स्वस्ति श्री मन्मथनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे शुक्लपक्षे तृतीयायां शुभतिथौ वासरः सौम्यवासरयुक्तायां मृगशिरो नक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभयोग एवं गुण विशेषण विशिष्टायाम् अस्यां वर्तमानायां शुभतिथौ महीपालगोत्रोद्भवस्य वीरवेङ्कटसत्यनारायण रेड्डी नामधेयस्य मम अनुकोंడి ధర్మపత్న్యాः ప్రవీణానామ్యాः మళ్ళీ మమ అని చెప్పండి కుమార్యాः మహీపాల గోత్రాయాः ప్రణతీనామ్యాः సౌభాగ్యవతి ప్రణతీనామ్యాः మమ కుమార్యాः వేదోక్త ఆయుషः అభివృద్ధ్యర్థం కన్యాదాన వివాహ శుభముహూర్త ఆరంభకాలే గణపతి పూజాం కలశ పూజాం వరుణ పూజాం భాషిక పూజాం రక్షాబంధన పూజాం చతుస్తంభ దేవతా పూజాం నవగ్రహ పూజాం మమ కుమార్యాः యావజ్జీవం సువాసిని సిద్ధ్యర్థం దీర్ఘ సౌమంగళ్య ప్రాప్త సిద్ధ్యర్థం గౌరీదేవి పరిపూర్ణ అనుగ్రహ కృపాకటాక్ష సిద్ధ్యర్థం కళ్యాణ గౌరీ దేవి దేవి పూజాం కరిష్యే. నువ్వు కూడా చెప్పకమ్మా. గౌరీ పూజాం కరిష్యే. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృण्वन्नोतिभिः सीदसादनं మహాగణపతిం ధ్యాయామి ఆవాహయామి ఇమం మే వరుణస్పతి హవమాచరయ వామవశ్రాజకే బ్రహ్మణా వందమాన సదాశా సేజమానో హవిర్భిः అహేనమానో వరుణేహ బోంధీషకం సమానాయ నాయ ప్రమోషీః అస్మిన్ గంగే యమునే చైవ గోదావరి సరస్వతి నర్మదా సింధు కావేరీ జలేస్మిన్ సన్నిధిం కురు అస్మిన్ త్వభయసకలతీర్థాధిపతి భాగీరథీ దక్ష్యాతాః పంచగంగా ప్రకీర్తితాః సకల పుణ్యనదీ జలానాం ఆవాహయామి తామ్రపర్ణి ప్రభృతి గంగాది పర్యంతం సమస్త పుణ్యనదీ జలానాం ఆవాహయామి స్థాపయామి పూజయామి చతుస్తంభ దేవతానామావాహయామి స్థాపయామి పూజయామి ఆగ్నేయ స్తంభ దేవతామావాహయామి నైరుతి స్తంభ దేవతామావాహయామి వాయు స్తంభ దేవతామావాహయామి ఆదిత్యాయ చ సోమాయ మంగళాయ బుధాయ చ గురు శుక్ర శనిభ్యశ్చ రాహవే కేతవే నమః అస్మిన్ మంటపే ఆదిత్యాది నవగ్రహ నవగ్రహ దేవతానామావాహయామి. स्थापयामि पूजयामि। ईशानां जगतोऽस्य वेङ्कटपतेः विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवाटरसिकां तक्षान्ति संवर्धनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। अलमेलवङ्गासमेत प्रसन्नश्री कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम्। श्रीवेङ्कटेश्वर चरणौ शरणं प्रपद्ये। वेङ्कटेश समो देवो न भूतो न भविष्यति। रामाय रामभद्राय रामचन्द्राय वेन्धसे रघुनाथाय नाथाय सीतायाः पतये नमः। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम्। सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्री रामचंद्र स्वामिनम् आवाहयामि। श्रीरामचन्द्र श्रितपारिजातः समस्तकल्याणगुणाभिरामः सीतामुखाम्बोरुह चञ्चरीकः निरन्तरं मङ्गलमातनोतु। ॐ गुरु ब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। साईश्वराय विद्महे श्रीनिवासाय धीमहि तन्नो बाबा प्रचोदयात्। ध्यानमूलं गुरोर्मूर्ति मन्त्रमूलं गुरोर्वाक्यं पूजामूलं गुरोः पदं ज्ञानमूलं गुरोः कृपा। सद्गुरु साईनाथ परब्रह्मणे नमः। आवाहयामि सर्वे सद्गुरुदेवतानाम् आवाह आदिशंकर जगद्गुरुदेवतानां शृंगेरी जगद्गुरुदेवतानां कांची कामकोटि जगद्गुरुदेवतानां रामानुज सद्गुरुदेवतानां राघवेन्द्र सद्गुरुदेवतानां साई सद्गुरूणां सर्वे मत सद्गुरुदेवतानां आवाहयामि स्थापयामि पूजयामि। गौरी ध्यानं करिष्ये। सनः पर्षतति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः कात्यायनां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पृथ्वी बहुलान उर्वीं भवतोकायतनयाय विश्वानि अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाजितगं सहमानमुग्रमग्निगुं हुवेम परमात् सतससात्। पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमेभ्यो अध्वरेषु सनाच्छहोतानव्यच्छसत्सि आञ्चाग्ने तनुवं पिप्रजस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवे विष्णोरनुसञ्चरेम पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्त। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। गौरीमिमाय सलिलानि तक्षत्येकपति विपतीशा चतुष्पति अष्टापति नवपति बभूविषे सहस्राक्षर परमे व्योमन्। महागणपत्यादि आराधित सकल देवताभ्यो नमः। एते गन्धाक्षतधूपदीप सर्वोपचारास्सालङ्काराः दशाङ्गं गुग्गुलोपेतं सुगन्धं च मनोहरम्। आग्रेजः सर्वदेवानां धूपोऽयं प्रतिगृह्यता। धूपमाग्रापयामि उद्देप्यस्वजातवेदो अघ्नन्निरतिं मम पशोगस्य मह्यमावह जीवनं च दिशो दिशः। महालक्ष्मी मङ्गलदीपं दर्शयामि। ॐ फलं मनोरथ फलं प्रददासि सदा नृणां। तां भ्रातृव्याज भ्रातृव्याजतां तां भ्रातृव्याज।